ललाटं लावण्य द्युति विमलमाभाति तव यत् ललाटं लावण्य द्युति विमलमाभाति तव यत् ललाटं लावण्य द्युति विमलमाभाति तव यत् द्वितीयं तन्मन्ये द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं मकुटघटितं चन्द्रशकलं द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्न्यासात् विपर्यासन्न्यासात् उभयमपि सम्भूय च मिथः उभयमपि सम्भूय च मिथः विपर्यासन्न्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्योतिः सुधालेपस्योतिः परिणमति राकाहिमकरः परिणमति राकाहिमकरः सुधालेपस्योतिः परिणमति राकाहिमकरः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्न्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्योतिः परिणमति राकाहिमकरः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्न्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्योतिः परिणमति राकाहिमकरः नेक्स्ट भ्रुवौ भुग्ने किञ्चित् भ्रुवौ भुग्ने किञ्चित् भुवन भयभङ्गौ व्यसनिनि भुवन भयभङ्गौ व्यसनिनि भ्रुवौ भुग्ने किञ्चित् भुवन भयभङ्गौ व्यसनिनि त्वदीये नेत्राभ्यां त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं मधुकररुचिभ्यां धृतगुणं त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये धनुर्मन्ये सव्येतरकरगृहीतं सव्येतरकरगृहीतं रतिपतेः रतिपतेः धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च प्रकोष्ठे मुष्टौ च
स्थगयति निगूढान्तरमुमे स्थगयति निगूढान्तरमुमे प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गौ व्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गौ व्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे नेक्स्ट आहस्सूते सव्यम् आहस्सूते सव्यम् तव नयनमर्कात्मकतया तव नयनमर्कात्मकतया आहस्सूते सव्यम् तव नयनमर्कात्मकतया त्रियामां वामन्ते त्रियामां वामन्ते सृजति रजनीनायकतया सृजति रजनीनायकतया त्रियामां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः तृतीया ते दृष्टिः दरदलित हेमाम्बुजरुचिः दरदलित हेमाम्बुजरुचिः तृतीया ते दृष्टिः दरदलित हेमाम्बुजरुचिः समाधत्ते सन्ध्यां समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं दिवसनिशयोरन्तरचरीं समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् आहस्सूते सव्यम् तव नयनमर्कात्मकतया त्रियामां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलित हेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् आहस्सूते सव्यम् तव नयनमर्कात्मकतया त्रियामां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलित हेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् नेक्स्ट विशाला कल्याणी विशाला कल्याणी
स्फुटरुचिरयोध्या कुवलयैः स्फुटरुचिरयोध्या कुवलयैः विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा धारा कृपाधारा धारा किमपि मधुरा भोगवतिका किमपि मधुरा भोगवतिका कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया बहुनगर विस्तार विजया अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम ध्रुवं तत्तन्नाम व्यवहरणयोग्या ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते नेक्स्ट कवीनां सन्दर्भस्थ बकमकरन्दैकरसिकम् कवीनां सन्दर्भस्थ बकमकरन्दैकरसिकम् कवीनां सन्दर्भस्थ बकमकरन्दैकरसिकम् कटाक्ष व्याक्षेप भ्रमरकलभौ कर्णयुगलम् कटाक्ष व्याक्षेप भ्रमरकलभौ कर्णयुगलम् कटाक्ष व्याक्षेप भ्रमरकलभौ कर्णयुगलम् कटाक्ष व्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ तव नवरसास्वादतरलौ अमुञ्चन्तौ दृष्ट्वा
तव नवरसास्वादतरलौ असूयासंसर्गात् अलिकनयनं किञ्चिदरुणम् असूयासंसर्गात् अलिकनयनं किञ्चिदरुणम् कवीनां सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् आमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूयासंसर्गात् अलिकनयनं किञ्चिदरुणम् कवीनां सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् आमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूयासंसर्गात् अलिकनयनं किञ्चिदरुणम् Let us practice once. ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्योतिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गौ व्यसनिने त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे आहस्सुते सव्यं तव नयनमर्कात्मकतया त्रियामां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् विशाला कल्याणी स्फुटरुचिरयोध्याकुवलयैः कृपाधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् आमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूयासंसर्गात् अलिकनयनं किञ्चिदरुणम्